ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। समिध्युवसे विषन्नग्ने विश्वाग्नायः एवस्वते समिध्यसे स नो वसूर्याभव सङ्गच्छत्वं संवदत्वं संवो मनांसि जानतां देवाभागं यथा पूर्वहे सन्ध्यानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्रयेषां समानमन्त्रमभिमन्त्रयेवाह समानेन ॐ हविषः जुहोमि समानीव आकुरुतिः समाना हृदयानि वः समानमस्तु ॐ मनो यथा वः सुसहाशति ॐ शान्तिः शान्तिः शान्तिः। ॐ श्रीगुरुभ्यो